दशमस्कन्धः अथ चतुर्विंशोऽध्यायः 24th chapter रागम् आरभि श्रीशुक उवाच भगवानपि तत्रैव बलदेवेन संयुतः अपश्यन्निव सङ्गोपान् इन्द्रियागकृतोद्यमान् तदभिज्ञोऽपि भगवान् सर्वात्मा सर्वदर्शनः प्रश्रयावनतो पृच्छत् वृद्धानन्दपुरोगमान् कथ्यतामेऽपि तक्कोऽयं सम्भ्रमो वा उपागतः किं फलं कस्य च उद्देशः केन वा साध्यते मकः एतद्ब्रूहि महान् कामः मह्यं शुश्रूषवेऽपितः न हि गोप्यं हि साधूनां कृत्यं सर्वात्मनामिह अस्त्यस्परदृष्टीनाम् अमित्रोदास्तविद्विषा उदासीनः हरिवद्वज्य आत्मवत्सुहृदुच्यते ज्ञात्वा च कर्माणि जनोऽयम् अनुतिष्ठति विदुषः कर्म सिद्धि स्यात् तथा न अविदुषो भवेत् तत्र तावत् क्रियायोगो भवतां किं विचारितः अथवा लौकिकस्तन्मे पृच्छतः साधु भन्यतां नन्द उवाच पर्जन्यो भगवानिन्द्रः मेघाः तस्यात्ममूर्तयः ते अभिवर्षन्ति भूतानां प्रीणनं जीवनं पयः तं तात वयमन्ये च वार्मुचापतिमीश्वरं द्रव्यैः तद्रेतसा सिद्धैः यजन्ते कृतुभिर्नराः तच्चेषेण उपजीवन्ति त्रिवर्गफलहेतवे पुंसा पुरुषकाराणां पर्जन्यः फलभावनः य एवं विसृजे धर्मं पारम्पर्यागतं नरः कामात् लोभात् भयात् द्वेषात् स वै नाप्नोति शोभनं श्रीशुक उवाच वचो निशम्य नन्दस्य तथान्येषां ऋजौकसाम् इन्द्राय मन्युं जनयन् पितरं प्राह केशवः श्रीभगवानुवाच कर्मणा जायते जन्तुः कर्मणैव विलीयते सुखं दुःखं भयं क्षेमं कर्मणैव अभिपद्यते अस्ति चेदीश्वरः कश्चित् फलरूपण्यकर्मणां कर्तारं भजते सोऽपि न ह्यकर्तुः प्रभुर्हि सः किमिन्द्रेणेह भूतानां स्वस्वकर्मानुवर्तिनाम् अनीशेन अन्यथा कर्तुं स्वभावविहितं नृणां स्वभावतन्त्रो हि जनः स्वभावम् अनुवर्तते स्वभावस्तमिदं सर्वं सदेवासुरमानुषं देहानुच्चावचान् जन्तुः प्राप्य उत्सृजति कर्मणा शत्रुमित्रम् उदासीनः कर्मैव गुरुः ईश्वरः तस्मात् सम्पूजयेत् कर्म स्वभावस्तः स्वकर्म कृते अञ्जसायेन वर्तेत तदेवास्य हि दैवतं नाजीव्येकतरं भावं यस्पन्यमुपजीवति न तस्मात् विन्दते क्षेमम् जारं नार्यसति यथा वर्तेत ब्रह्मणा विप्रः राजन्यो रक्षया भुवः वैश्यस्तु वर्तया जीवेत् शूद्रस्तु द्विजसेवया कृषिवाणिज्यगो रक्षा कुसीदं तुर्यमुच्यते वार्ता चतुर्विधा तत्र वयं गोवृत्तयः निशं सत्त्वं रजस्तमैति स्थित्युत्पद्यन्त हेतवः रजसा उत्पद्यते विश्वम् अन्योन्यं विविधं जगत् रजसा चोदिता मेघा वर्षन्त्यम्बूनि सर्वतः प्रजाः तैरेव सिद्ध्यन्ति महेन्द्र किं करिष्यति ननः परो जनपदारग्रामारगृहावयं नित्यं मनोकसस्तात् वनशैलनिवासिनः तस्मात् गवां ब्राह्मणानामद्रेश्च आरभ्यतां मकः य इन्द्रयागसंभाराः तैरयं साध्यतामकः पच्यन्ता विविधा पाकाः सुपादापायसादयः संयाम अपूपशुष्कुल्यः
सर्वदोहश्च गृह्यताम् ऊहन्तामग्नयः सम्यक् ब्राह्मणैर्ब्रह्मवादिभिः अन्नं बहुविधं तेभ्यो देयं वो धेनुदक्षिणाः अन्येभ्यश्चाश्वचाण्डाल पतितेभ्यो यथार्हतः यवसञ्च गवां दत्त्वा गिरये दीयतां बलिः स्वलङ्कृता भुक्तवन्तः स्वनुलिप्ता सुवासः प्रदक्षिणं च कुरुत गोविप्रानलपर्वतान् एतन्मम मतं तात क्रियतां यदि रोचते अयं गो ब्राह्मण अद्रीणा मह्यं च दयितो मकः श्रीशुको उवाच कालात्मना भगवता शक्रदर्पं जिगांसता प्रोक्तं निशम्य नन्दाद्याः सात्वगृह्णन्त तत्त्वचः तथा सव्यदतुः सर्वं यदाहमधुसूदनः वासयित्वा स्वस्येनं तद्द्रव्येण गिरिद्विजान् उपहृत्य बलीन् सर्वान् आदृताय वसं गवां गोधराणि पुरस्कृत्य गिरिं चक्रुः प्रदक्षिणम् अनांसि अनरत्युक्तानि ते चारुह्यस्मनं कृताः गोप्यश्च कृष्णवीर्याणि गायन्त्यः सद्विजाश्रः कृष्णस्तु अन्यतमं रूपं गोपविश्रम्भणं गदः शैलोऽस्मीति ब्रुवन् भूरि बलिमाददत् बृहद्वपुः तस्मै नमो वृजधनैः सह चक्रे आत्मने अहो पश्यत शैलोऽसौ रूपिणः अनुग्रहं व्यधात् एषोऽवजानतो मर्त्यान् कामरूपी वनूकसः हन्ति ह्यस्मै नमस्यामः शर्मणे आत्मनो गवाम् इति यद्रिगोद्विजमखं वासुदेवः प्रणोदिताः यथा विदायते गोपाः सह कृष्णा व्रजं ययुः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे चतुर्विंशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।